डॉक्टर वरलक्ष्मी अत्र दृश्यते। वरलक्ष्मी मल्हर आं महोदय। महोदयानां परिचयं ददातु। अस्तु महोदय। आरम्भं करोतु। अवश्यम् अवश्यम्। एकनिमिषम्। भगिनी भवती सिस्टम मध्ये अपि ऑन कृतवती अस्ति। रीसौण्ड् आगच्छति एकत्रैव नास्ति, अहं सिस्टम् मध्ये नास्मि, केवलं दूरवाण्या एव अस्मि। एकनिमिषम्। अद्यतन व्याख्यानमालायाः व्याख्याता अस्ति श्रीमान् मल्हर अरविन्द कुलकर्णिवर्यः। अयं महोदयः IIT मुम्बै विश्वविद्यालये प्राचार्यः। यूनिवर्सिटी आफ् मुम्बै, यूनिवर्सिटी आफ् पुणे इत्येतयोः विश्वविद्यालयोः अधिगत संस्कृतविद्यः अस्ति। पुणे विश्वविद्यालयतः PhD उपाधिं प्राप्नोत्। PhD उपाधेः विषयः अस्ति काशिकायाः समीक्षात्मकम् अध्ययनम्। महोदयस्य शोधक्षेत्राणि सन्ति संस्कृत लैंग्वेज, पाणिनियन ग्रामर, कॉम्पिटेशनल लिंग्विस्टिक्स, फिलॉसफी ऑफ लैंग्वेज। महोदयस्य अध्वर्यवे 10 छात्राः PhD उपाधिम् अलभन्त। षण्णां शोधछात्राणां PhD शोधः प्रचलति। महोदयः 7 पुस्तकानि व्यरचयत्। शताधिक शोधपत्राणि अंतर्राष्ट्रीय राष्ट्रीय शोधपत्रिकासु मुद्रितानि। प्रकल्पाः संस्कृत वर्डनेट, इंडियन लैंग्वेज कॉर्पोरा 2, डेवलपमेंट ऑफ डिपेंडेंसी ट्री बैंक फॉर इंडियन लैंग्वेजेस, हिंदी शब्दमित्रा, ए डिजिटल एड इन टीचिंग एंड लर्निंग हिंदी, critical edition of Kashika Vritti. International projects towards a critical edition of the Kashika Vritti from University of Cambridge, UK, and sponsoring agency is British Academy, UK. महोदयः नैकैः बिरुदैः अंचितः। Institute Chair Professorship at IIT Bombay, received Excellence in Teaching Award from IIT Bombay in 2017, member of the committee to review recommendations of the first Sanskrit Commission in 2012 and 13, received Latkar Shastri Award from Maharashtra Seva Sangh in 2013, received Joint Research Award from British Academy in 2011, received Indo-Swiss Joint Research Award from Government of Switzerland for teaching and research, received Pandit Satwalekar Award from Satwalekar Pratishthan Pune in 2010, and received Indo-Swiss Joint Research Award from Government of Switzerland for teaching and research work in 2009. Received the Maharshi Badarayan Vyas Award from the President of India for the year 2009. He is also visiting professor in Departamento di Lingue, Lettere e Beni Culturali, Volta di Studi Umanistici, University of Cagliari, Italy, from 2019. संस्कृत अकादम्याः पक्षतः श्रोतॄणां सर्वेषां पक्षतः अहं मल्हर कुलकर्णिवर्याय हार्दं स्वागतं व्याहरामि। नमस्कारः। संस्कृत अकादम्याः
षट्षष्ट्यब्द संवत्सर समारोहे आयोजितायाम् अस्यां वाक्सरितायाम् इदं पंचमं पुष्पं मया समर्प्यते इति चिन्तनेन मम चेतः अत्यन्तं प्रमोदम् अनुभवति। पुण्यपत्तने अस्माकं गुरुचरणाः प्रमोद लाडे शास्त्रिणः तेषां सान्निध्यं मया लब्धं। तेषामपि अस्य काशिकाग्रन्थस्य उपरि मम च तत्र कृते कार्ये प्रोत्साहनम् आदरभावः नितरामासीत्। अतः तान् गुरुचरणान् इदं प्रथमतया मम नमस्कारान् समर्पयामि। अस्याः अकादम्याः ये भूतपूर्वाः अध्यक्षाः इदानीं कविकुलगुरु कालिदास विश्वविद्यालयस्य कुलगुरुपदम् अलङ्कुर्वाणाः प्रोफेसर श्रीनिवास वरखेड़ी महोदयाः ये तेषां चरणेषु अपि नतिततीः तत्र समर्पयामि। अकादम्याः अध्यक्षवर्येभ्यः अपि अंजलिं नमस्काराणां प्रदाय इदानीं मम कथनस्य मम भाषणस्य प्रारम्भं करोमि। मया यद् उच्यमानं तत्र सहाय्यभूतं किमपि प्रदर्शनमपि प्रेजेंटेशन् अपि मया सज्जीकृतमस्ति। तर्हि प्रथमं तदधुना अहं सर्वेषु प्रत्यक्षं कारयामि। किं सर्वे जनाः इदं द्रष्टुं शक्नुवन्ति? ओम ओम महोदय, ओम महोदय। अस्तु, तर्हि उपस्थितानपि सर्वान् प्रणम्य प्रारभेऽहम्। काशिकावृत्तिग्रन्थस्य अनया अकादम्या प्रकाशिताया आवृत्तिः यत् संस्करणं तस्य कश्चन अध्ययनविशेषः अस्माभिः क्रियमाणः गतेभ्यः केभ्यश्चन संवत्सरेभ्यः तस्य फलम् अत्र प्रस्तौमि। गते संवत्सरे IIT खड़गपुर मध्ये आयोजितायाम् एकस्यां परिषदि अस्मिन्नेव संदर्भे पत्रद्वयम् अस्माभिः पठितम् आसीत्, तच्च मुद्रितमपि ACL एन्थोलॉजी मध्ये अपि
तस्य पत्रस्य समावेशः जातः इति नितरां मोदावहम् अस्माकम्। अधुना विशिष्य अस्य ग्रन्थस्य विषये, अस्य संस्करणस्य विषये किञ्चित् उच्यते। Sanskrit Academy, Osmania University, Hyderabad, published the critical edition of the Kashika Vritti in 1969 onwards in 3 volumes. The first 2 volumes contained the text of the Kashika Vritti, and the third volume contained various indices. In 2008, for the benefit of scholars, this edition got republished in 1 volume, merging volumes 1 and 2 published earlier in 1. And this has indeed served the world of scholars more. Let us look at some of the very important features of this edition. There are some 4 features that I have enlisted. The first feature is the material on which this edition was based. This is the only edition till then which has used 8 manuscripts. There are so far more than 10 editions published, and till this edition was published, already 4 or 5 editions of this text were published. Consulting more or less all of them, this edition was prepared, and apart from the published texts, this edition also consulted 8 manuscripts. The manuscripts that it consulted were mainly written in Grantha, Devanagari, Malayalam and Telugu scripts. It used the first ever printed edition of 1876, edited by Pandit Balashastri Ranade as its source, and other editions like 1952 edition and 1965 edition. It also used the manuscript with handwritten notes of Liebig, Bruno Liebig. This was supplied to the institute by Professor S.M. Katre, Pune. It created the sigla to designate these and several other sources. It also provided list of references at the beginning, which were referred to in the text. The other feature of this edition is, which is very important for me, is the respect this edition showed towards the current grammatical tradition. In India, the current Paninian grammatical tradition continues mainly with the teaching of the Vaiyakarana Siddhanta Kaumudi. I have seen, and I see it even now, that some scholars, they do not know either, or they decide on their own not to take into account the current tradition. They simply want to do the historical work, and they do not care also sometimes about what the current tradition thinks. Vaiyakarana Siddhanta Kaumudi is an integral part, is a main proponent of this current tradition, and Hyderabad edition of the Kashika Vritti respected this current tradition, and therefore it showed the high importance that the current tradition ascribes to the Vaiyakarana Siddhanta Kaumudi by showing the number of the sutra in the Ashtadhyayi side by side with the number of the sutra as found in the Vaiyakarana Siddhanta Kaumudi, knowing fully well that the current tradition of Vaiyakarana Siddhanta Kaumudi will have trained scholars in the grammatical tradition, so they will directly want to relate to the sutras in the Kashika Vritti to the sutras in the Vaiyakarana Siddhanta Kaumudi. This is a great help if we look at the current text of this Hyderabad edition. You can clearly, you can straight away go back to the Vaiyakarana Siddhanta Kaumudi. This edition also used the standard edition of the Vaiyakarana Siddhanta Kaumudi published by
Nirnay Sagar Press, Mumbai. This is for ready reference, and this has eased the Vyakarana study quite a lot. There are various kinds of references provided in this text. The references to Vedic passages is extremely important. There are various references which have brought to light various such aspects as far as the Vedic passages are concerned. In fact, later on, there is also a book published by Wilhelm Rau collecting all the Vedic passages available in the Kashika Vritti. There are references to Vartikas, various types of Vartikas, Shloka Vartikas and Gadya Vartikas, Upasankhana Vartikas, and so on. They are collected and also referred to. The text of the Kashika Vritti, wherever it is referring to text in the Vyakaran Mahabhashya, even that is also referred to. And there are some other passages which are also referred to in this particular edition, which was not the case earlier. There are various indices. So the indices of Vartikas is extremely important. Various scholars I know have also done PhD research based on these indices. There is index of examples that is also extremely important. One of the key features, this should be feature 5, is that of apparatus, a very unique feature, which until then none other edition has matched with. This is the first ever edition of the Kashika Vritti that presented the apparatus containing material from various sources in a consistent manner. On each and every page you will find apparatus, wherein information collected from manuscripts is noted down along with the sigla presented at the beginning of the edition. It also consisted, this apparatus also consisted information from the first printed edition as well as from, most importantly, the commentaries. It also gave information from other printed editions as well, and therefore this apparatus served a very useful tool for comparison of the text. It also provided useful information about the transmission of this text. Most important thing is this apparatus is provided in Sanskrit. These are some of the very important features, and this is the reason why this edition assumes quite a lot of significance as far as the study of the Kashika Vritti is concerned. Kashika Vritti, as we all know, is not a direct part of the traditional curriculum of the Vyakarana Shastra. There are various reasons for this. I will not go into the deep sense of this. I will not go deeper into this argument. I will just note that there are a lot of reasons why this is not part of the current mainstream grammatical curriculum all over India as far as traditional education is concerned. In the university education system, this text has got some space and this is very much studied. In another tradition, that is of Arya Samaj, this text is the main text prescribed for study. Now, the point is, whatever is the stage of importance that this particular text is given as far as the education of Vyakarana is concerned, nobody can deny the fact that this text is historically extremely important because it explains each and every sutra in the Ashtadhyayi of Panini, which even the great Vyakarana Mahabhashya also does not do for its own reasons. According to the estimate of Franz Kielhorn, Vyakarana Mahabhashya has commented on 1,300 sutras out of the approximate 4,000 sutras in the Ashtadhyayi. There are almost 400 plus approximately sutras which are also mentioned in the Mahabhashya. Thus, therefore, overall, we can say that Vyakarana Mahabhashya is commenting upon or showing awareness of
approximately 1,700 sutras. So what happens to the remaining 2,300 sutras? It is this text of Kashika Vritti which assumes extreme importance in the interpretation of at least these sutras and also the earlier sutras as well. Because in the sutras on which the Mahabhashya has commented, the Kashika Vritti is also behaving in an important, responsible manner, bringing in, along with the Mahabhashya tradition, some other traditions also, materials from those traditions also. And that is the reason why it becomes very important to have an edition of this kind prepared by the Osmania University Sanskrit Academy. And that is the reason why this is a very important edition. And this academy needs to be thanked by the Indological community for bringing this text out. And because it has also provided so many tools in the hands of the Indologists to study this text seriously. Even for traditional Sanskrit grammarians who study Vaiyakarana Siddhartha Kaumudi, this text is this edition brought out by the Osmania University Sanskrit Academy is extremely important, an important tool. Now, if we look at some critical aspects related to this edition, I'm going to take into account some previously published material in the form of a review written by Robert Birwe in 1973 in the Zeitschrift der Deutschen Morgenländischen Gesellschaft, a review of the first edition of this volume of this edition, in which there is some criticism leveled against the edition, namely that it took into consideration only 8 manuscripts. They mainly belong to the southern region of India. This particular edition does not provide any criterion for selection of readings as part of the printed edition. There is no interrelation of manuscripts shown, how the 8 manuscripts are interrelated. That means the reader does not know whether there are some copies within these 8 manuscripts, whether one manuscript is copying from the other one, which one is older, and so which readings are more historically original and so on, historically older and so on. No readings are discussed and no explanation of readings are provided. So these are some of the criticisms leveled against this edition way back in 1973. There is another book by Bhimsen Shastri published in 1979 in which there are some other types of criticisms leveled against this edition, saying that there are certain readings in the edition which go against the traditionally available direct first commentary, historically also very closer and older, namely the Nyasa. There are certain readings which do not fit into the context and yet they are selected. There are some other readings which are wrongly printed. And there are some other scholars who have also criticized some readings available in this edition as wrong readings. And we need not go into all those details right now, but a list of such readings is also ready and we should take help of those readings. So here is a list of the printed editions of the Kashika Vritti as available to us so far, in which Hyderabad edition assumes an extremely important place. It claimed itself as a critical edition. Let us now look at some points in which I have tried to collect and compare the printed editions of the Kashika Vritti together with this Hyderabad edition. This is the first example. There is a Sutra 2.2.6, and as you can see, Hyderabad edition immediately points out the Vaiyakarana Siddhanta Kaumudi number of this sutra. Nai samarthena subantena samasyate tatpurushascha samaso bhavati. Na brahmanaha abrahmanaha avrushalaha. Now, in most of the editions, as I mentioned earlier, there is another Vartika found
in this text. Nayo nalopas tingikshepe, and then there is an example, apachasitvam jalma. In the Hyderabad edition, this Vartika is missing. This Vartika is, however, placed in the apparatus. Now, as we saw earlier, this edition does not explain why this Vartika is not part of the main body of the text of the Kashika Vritti and why it should be noted down as a variant in the apparatus. This explanation is very important. This explanation should be provided in the edition. And this is what is not provided. This should be provided. So it will be clear to the reader if this Vartika is indeed part of the main body of the text or not, and why. Whatever will be the decision of the editors is that this is not part of the body of the text. So why is this not part of that text? This explanation is extremely important and it is required because it is there in the first ever printed edition. So what prompted the editors to not include it in the text of the Kashika? This is what is the question. This needs to be answered. This particular Vartika is taking care of examples like this, quoted in the next slide, Shishupala Vadham 15.33, in which Shri Krishna is being censured by Shishupala before Shishupala Vadha actually occurs. And in this case, the word aghatate, also written in bold and underlined on the slide, needs an explanation, in which case the previous Vartika, Nayo nalopas tingikshepe, is quoted and then the explanation is provided. All that is accepted, but still, does this Vartika form part of the main body of the text in the Kashika Vritti? That is the question. And if Mallinatha is quoting this Vartika on Shishupala Vadham 1533, then why is it that the Hyderabad edition is omitting this Vartika in the main body of the text of the Kashika Vritti? This is the question. This needs to be answered. Let's go to the next case on 3.2.140. Trasi Vruddhi Drashik Shipik Nahu. This is the text. The explanation given in the Hyderabad. This is what is I am puzzled as to which Shipno is concerned needs to be provided. नत्वरहितं रूपम् अपरस्मिन् च नत्वसहितं रूपं दृश्यते
अत्र कश्चन निर्णयो तत्र रोरि इति सूत्रं रेफस्य रेफे परतो लोपो भवति। तेन अपदान्तस्यापि रेफस्य लोपो भवति जर्गृधेः अजर्घाः अपदान्तस्य इत्यस्य स्थाने पदान्तस्य इति पाठः। अकादम्या क्षम्यतां तत्र कश्चन खण्डः आगतः, क्षम्यताम्। एवञ्च रोरि इत्यत्र अपदान्तस्य इति पाठः अस्मिन् पुस्तके अन्येषु पुस्तकेषु अन्यः पाठो दृश्यते। एवमेव क्षणं हेलो हां कळलं मला, चल झालं परत, चल अच्छा।
अधुना अग्रिमम् उदाहरणं सिप् बहुलं लीटि इत्यत्र तत्र पताति दिद्युत् इति उदाहरणम् अस्मिन् पुस्तके वर्तते। न्यासे तावत् पदाति दिद्युत् इत्युदाहरणं वर्तते। एवञ्च अत्र योऽयं भेदः तत्र कारणं स्पष्टीकर्तव्यं यच्च आवश्यकम्। अग्रिमम् उदाहरणं द्विगौ प्रमाणे इत्यस्य सूत्रस्य। तत्र प्राच्य सप्तशमः गान्धारी सप्तशमः इति पाठः इति उदाहरणानि। तत्र पुनः न्यासग्रन्थे टीकायां प्राच्य सप्तसमः गान्धारी सप्तसमः इति पाठो लभ्यते। एवञ्च अत्रापि पाठे वैषम्यस्य प्रयोजनं स्पष्टीकर्तव्यम् आवश्यकं, स्पष्टीकर्तव्यम् एतच्च आवश्यकम्। तुल्यास्य प्रयत्नं सवर्णम् इत्यपरं सूत्रम्। अस्मिन् सूत्रे प्रयत्नग्रहणं किम् इचु यशानां तुल्यस्थानानां भिन्नजातीयानां मा भूत् किञ्च स्यात् अरुः च्युतति इत्यत्र झरोझरि सवर्णे इति शकारस्य चकारे लोपो भवति, लोपः स्यात्। अत्र अरुः च्युतति इति उदाहरणापेक्षया अरुश्च्युतति इत्युदाहरणम् अस्मिन् स्थाने समीचीनम् इति भाति। एवञ्च एतद् उदाहरणम् अत्र देयम् इति अभिप्रायः। तत्र अपरम् उदाहरणं यस्सौ इति सूत्रम्। इदमो मकारस्य यकारादेशो भवति सौ परतः, ततश्च इयम् इति रूपं साध्यते। अत्र मकारस्य इत्यस्य स्थाने दकारस्य इति पाठः आवश्यकः पुस्तके अस्मिन्। एवञ्च अयमेव समीचीनतरः पाठः प्रतिभाति। पुनः दधस्तथोश्च इति अपरं सूत्रं। दधस्तथोश्च अस्मिन् सूत्रे दधः इति दधातिः कृतद्विर्वचनो निर्दिश्यते। तस्य झलन्तस्य बशः स्थाने भषादेशो भवति। अत्र पुनः झषन्तस्य इत्येव पाठः साधुर्प्रतिभाति। अधुना गणपाठस्य विषये किञ्चिदहं वक्तुमिच्छामि। गणानां महत्त्वं सर्वत्रैव व्याकरणे सर्वेष्वेव ग्रन्थेषु स्वीकृतं वर्तते, किन्तु तेषां गणानां निश्चितं स्वरूपं किं कीदृशञ्च अस्मिन् विषये सर्वत्रैव सन्देहो वर्तते। महद्भिः विद्वद्भिः तत्र यत्नोपि विहितः, किन्तु तत्रापि इदानीमपि निश्चयेन वक्तुं वयं न शक्नुमः। अधुना गणसूत्राणां विषये भिन्नेषु काशिकावृत्तिपुस्तकेषु प्रसिद्धेषु या संख्या तेषां गणानां गणस्थितानां शब्दानां च वर्तते, तासां संख्यानामपि अध्ययनं यदि कुर्मः तर्हि अधो निर्दिष्टं चित्रम् उपलभ्यते। अधुना अहं केषाञ्चन गणानां साहाय्येन इदं चित्रं स्पष्टीकर्तुम् इच्छामि। एकः अस्मिन् स्लाइड् मध्ये तेषां गणानां निर्देशः कृतो वर्तते, येषाम् अत्र अध्ययने अस्माभिः निर्देशः कृतः। सर्वादिगणः, स्वरादिगणः, याजकादिगणः, राजदन्तादिः, वृषादिः, लोहितादिः, सुखादिः, कण्डवादिः, नन्द्यादिः, गरैहादिः, पचादिः, अजादिः, स्वस्रादिः, सपत्न्यादिः, गौरादिः, सुषामादिः। एतेषां षोडशगणानाम् अध्ययनं कृत्वा अस्माभिः किं लब्धं तदधुना प्रस्तौमि। प्रथमं चित्रं तावत् सर्वेषु पुस्तकेषु येषां गणानां शब्दसंख्या अत्यन्तं समाना, तादृशाः त्रयो गणाः। सर्वादीनि सर्वनामानि इति एकः प्रथमः, अन्ये च तत्र गणाः, लोहितादिः इत्यादि।
एतेषु गणेषु सर्वेषु मुद्रितपुस्तकेषु समाना संख्या शब्दानाम् उपलभ्यते। तत्र गणसूत्राणामपि संख्या सर्वत्र समानैव उपलभ्यते। पुनः अन्ये गणाः केचन स्वरादिनिपातमव्ययं राजदन्तादिषु च व्याजकादिषु च इत्यादयः तेषु उपलब्धमुद्रितपुस्तकेषु या गणसंख्या वर्तते तत्र कश्चन भेदः, महान् भेदो यद्यपि नास्ति तथापि अवश्यमेव कश्चन भेदः तत्र दृश्यते एव। तस्य निर्देशः अत्र कृतः वर्तते। केचन गणा एवं सन्ति येषां मध्ये पुनः गणेषु स्थितानां शब्दानां मध्ये वार्तिकानां च मध्ये तत्र अधिकः कश्चन भेदः दृश्यते। तेषां संख्या अत्र निर्दिष्टा, तेषां निर्देशः अत्र कृतः वर्तते। अधुना अत्र द्वयोः गणयोः निर्देशः कृतः यत्र कश्चन अधिकः भेदः दृश्यते। यथा तृतीयाध्याये तत्र यः पचादिः गणो वर्तते तत्र हैदराबाद पुस्तके 34 शब्दाः सन्ति तस्मिन् गणे। प्रथमे मुद्रितपुस्तके तावत् 31 शब्दाः, अन्येषु 33 शब्दाः, 35 वा शब्दाः। एवमेव अजादिगणेऽपि हैदराबाद पुस्तके 34 शब्दाः, अन्येषु पुस्तकेषु 33, 36, 40, 34 वा। एवञ्च अत्र अधिको भेदो दृश्यते। इतोर्ध्वम् अस्मिन् गणे महान् भेदो दृश्यते। एवञ्च हैदराबाद पुस्तके 14,100 शब्दाः तस्मिन् गणे, तत्र फुट्नोट् रूपेण 15 शब्दाः निर्दिष्टाः, 6 गणसूत्राणि निर्दिष्टानि। प्रथमपुस्तके तावत् गणसूत्रद्वयमेव निर्दिष्टं, 5 शब्दाः फुट्नोट् द्वारा प्रस्थापिताः। एवमेव अन्येषु अपि मुद्रितपुस्तकेषु महान् भेदो दृश्यते। कपिलदेव शास्त्री महोदयैः क्रिटिकल एडिशन ऑफ गणपाठ इति कार्यं कृतमस्ति, तत्रापि भेदो दृश्यते। तस्मिन् पुस्तके 32,100 मिताः शब्दाः अस्मिन् गणे, 5 गणसूत्राणि च। हैदराबाद पुस्तके तावत् 14,100 तत्र शब्दाः, अपि च 6 गणसूत्राणि। एवञ्च अत्र अयं महान् भेदो दृश्यते शब्द संख्यायाम्। सुषामादिषु च इति अयं गणः, तत्र तावत् मुद्रितपुस्तकेषु महत्तमः भेदः। एवञ्च हैदराबाद पुस्तके 23 शब्दाः, तत्र 3 गणसूत्राणि। अन्येषु केषुचन पुस्तकेषु यथा प्रथमं मुद्रितपुस्तके 13 शब्दाः, श्रीनारायण मिश्र महोदयैः संपादिते पुस्तके 15 शब्दाः, ईश्वरचंद्र इत्येतैः 2010 मध्ये मुद्रिते पुस्तके 18 शब्दाः। तत्र 3 गणसूत्राणि हैदराबाद पुस्तके, अन्येषु पुस्तकेषु कुत्रचन गणसूत्रद्वयं, कुत्रचन गणसूत्रमेव नास्ति। एतादृशी स्थितिः। एवञ्च गणसूत्राणां विषये एवं महान् भेदः तत्र दृश्यते। एतेषां सर्वेषां मुद्रितपुस्तकानां यदि सम्बन्धः प्रतिष्ठापनीयः इति चेत् एतादृश आकृत्या, विशिष्य सुषामादिषु च इत्यत्र एतादृशसम्बन्धः अस्माभिः स्थापयितुं शक्यते। एवञ्च अधुना एतैः सर्वैः बिन्दुभिः अहम् इदमेव कथयितुम् इच्छामि यत् अस्मिन् काशिकावृत्तिपुस्तके यद्यपि हैदराबाद संस्थानेन प्रकाशिते संस्करणे 8 हस्तलेखानां तत्र विनियोगः कृतः,
तथापि तत उत्तरमपि बहुभिः सम्पादकैः बहूनां तत्र बहुषु संस्करणेषु स्वीयं स्वीयं मतम् आधृत्य बहु परिवर्तनं कृतं वर्तते। गणपाठेषु तु बहु परिवर्तनं जातमस्ति। तत्सर्वं विचिन्त्य पुनरेकवारं गणपाठानां मुद्रितं संशोधितं च संस्करणं करणीयम् इति आवश्यकता वर्तते। अतः अन्येषु अपि बहुषु स्थलेषु तेषु ये पुस्तकेषु ये पाठाः निर्दिष्टाः तेषामपि पुनः विचारं कृत्वा मन्ये हैदराबाद उस्मानिया विश्वविद्यालय संस्कृत अकादम्या प्रकाशितं यद् काशिकावृत्तिपुस्तकं तत् पुनरेकवारं मुद्रापणीयम् अवश्यं, तत्र च संशोधनं कार्यम् अपि च आधिक्यमपि तत्र करणीयम् इति तत्र निष्कर्षः इति आयातम्। इदं यद् पुनः परिवर्धितं संस्करणं भवेत् तत् किं कुर्यात् इति चेत् इतः पर्यन्तं काशिकावृत्तेः 70+ हस्तलेखाः सर्वत्रैव भारतदेशे भारतात् बहिः विदेशेषु सर्वत्र उपलब्धाः। तेषां सर्वेषां संकलनं कृत्वा तेषां साहाय्येन अस्य पुस्तकस्य पुनर्मुद्रणं पुनश्शोधनं कर्तुं शक्यं, तच्च अवश्यं करणीयम्। विनियुक्ताः ये हस्तलेखाः तेषां मध्ये यः परस्परं सम्बन्धः, कः हस्तलेखः कस्मात् हस्तलेखात् तत्र लिखितः इत्यपि यदि प्रदर्शितं तर्हि तस्य हस्तलेखस्य मूल्यमपि अस्माभिः अधोरेखितं कृतं भवेत्। ततश्च ये टीकाग्रन्थाः उपलब्धाः तेषां टीकाग्रन्थानां ये टीकाग्रन्थाः उपलब्धाः तन्त्रप्रदीप इत्यादयः तेषामपि विनियोगः अवश्यं कर्तव्यः। ततश्च काशिकावृत्तिग्रन्थस्य उद्धरणानि अन्येषु व्याकरणशास्त्रीयग्रन्थेषु यत्र यत्र उपलभ्यन्ते तेषां संकलनम् एकस्मिन् पुस्तके मया कृतमस्ति। तेषामपि उद्धरणानां संकलनं कृत्वा तेषामपि साहाय्येन अयं पाठः पुनः संशोधनीयः। ततश्च क्रिटिकल अपरेटस् मध्ये संशोधितपाठस्य साहाय्यार्थम् इदं सर्वमपि साहित्यं तत्र अवश्यं देयं भवेत्। यश्च पाठः अस्माभिः संशोधितः, यश्च पाठः स्वीकृतः, तदर्थं ये निकषाः अस्माभिः तत्र उद्धृताः, येषां निकषाणां साहाय्येन तस्य पाठस्य चयनम् अस्माभिः कृतं, तदपि सोऽपि निकषः तत्र अवश्यं देयः, येन च पाठकस्य मनसि यः वैयाकरणसिद्धान्तकौमुदस्य अध्येता तस्यापि मनसि यदा कौमुदीकारः ब्रूते, यथा क्षस्याचि इत्यस्मिन् सूत्रे क्षस्य तत्र लोपो भवति, अजादौ तङि इति वक्तव्यम् इति तत्त्वबोधिनीकार प्रब्रूते। कौमुद्यामपि अजादौ इति कश्चन पाठः, किन्तु तत्त्वबोधिनीकारेण अजादौ तङि इति तत्र उक्तमस्ति। काशिकाकारस्य अनुसरणेन इत्यपि ग्रन्थकारः तत्त्वबोधिनीकारः तत्र निर्दिष्टवान्। एवञ्च तस्य कौमुदीग्रन्थस्य अध्येता यः वर्तते तस्यापि कृते पुनश्शोधितं मुद्रितं संस्करणम् अतीव उपयोगी भवेत् इति अस्माकम् आशा अस्ति। तदर्थं तन्त्रज्ञानस्यापि विनियोगः कर्तव्यः। तत्र बहु तन्त्रज्ञानं विकसितमस्ति। क्रिटिकल अपरेटस् सिद्धतायै तस्य विनियोगः कर्तुं शक्यः। फाइलोजेनेटिक् सॉफ्टवेयर्स, फाइलोजेनेटिक्स् इति काचन ज्ञानशाखा वर्तते। तत्र यद् उपलब्धं सॉफ्टवेयर अपि विनियोगः अत्र कर्तव्यः।
अस्माभिः IIT मुम्बै मध्ये टेक्स्चुअल हिस्ट्री टूल इति किमपि निर्मितमस्ति, ग्रन्थे इतिहासदर्शकं यन्त्रमिति, तस्यापि विनियोगः तत्र वर्ड एम्बेडिंग्स माध्यमेन इदं सॉफ्टवेयर, इदं यन्त्रं तत्र परस्पर हस्तलिखितानां परस्पर सम्बन्धं प्रदर्शयति। एवञ्च एतस्य सहाय्येन अवश्यमेव एतादृशस्य वा कस्यापि यन्त्रस्य सहाय्येन इदं कार्यं कर्तुं शक्यम्। अतः पुनः अस्माकं निष्कर्षः अयम्, इदं काशिकावृत्तिपुस्तकः संशोधनीयम् अपि च पुनर्मुद्रणीयम्। एवञ्च अनेन निकषेण अहमत्र विरमामि। अस्याः संस्थायाः सर्वेभ्यः अधिकारिभ्यः, विशिष्य मुद्रलक्ष्मी महाभागाभ्यः, सुब्रह्मण्यं महोदयेभ्यः सर्वेभ्यः अपि मम नमस्कार अंजलीन् अहं ददामि। सर्वेभ्यश्च धन्यवादान् वितीर्य धन्यवादाः। मम ये दोषाः तेषां कृते अहं क्षमाम् अपि अत्र अधुनैव याचे। एतेषाम् आनरण्यम् अवश्यमेव मया तत्र स्वीकर्तव्यं, वक्तव्यं च। एविन् कार्स् महोदयः केम्ब्रिड्ज् विश्वविद्यालयः, सरोजा भाटे महोदया अस्माकं गुरुचरणा वर्तते, नोएमी वेर्दॉन, बालासाहेब वाघ, निलेश जोशी, इरावती कुलकर्णी महोदयाः, मम च अन्ये सर्वेपि छात्राः, यैः इतः परम् अस्य ग्रन्थस्य संशोधने मम साहाय्यं कृतमस्ति, सर्वेषामपि आदरण्यम् अहं प्रकटयामि। इतः पर्यन्तं प्रकाशिताः अस्माभिः लेखाः, पुस्तकानि च, तेषाम् इयं सूचिः। ततश्च धन्यवादाः। अधुना यदि कश्चन प्रश्नः अथवा काचन टिप्पणी अस्ति चेत् अवश्यमेव अहं शुश्रूषुः यथाशक्ति च तत्र प्रतिविधानमपि कर्तुम् इच्छामि, अपि च स्वीकारमपि कर्तुम् इच्छामि। मन्ये समयपालनं मया कृतं, मध्ये कश्चन विलम्बः जातः, अतः तदर्थमपि अहं क्षमा। न तथा न कृत भूरि परिश्रमैः भवद्भिः इदानीं यत् अस्माकं काशिकायाः विषये व्याख्यानं श्रावितमस्ति एतावत्पर्यन्तं, तस्मिन् विषये वयं सर्वेपि धन्याः महोदय। एवम् अत्र ये विद्यन्ते इदानीं तेषां सर्वेषां कृते किञ्चित् एतद् वदामि। अस्माकं काशिका संस्कृत अकादमी पक्षतः काशिका 1969 तमे वत्सरे आर्येन्द्र शर्मा महोदयेन तत्र खण्डेराव देशपाण्डे एवञ्च DG पाध्ये इत्येताभ्यां द्वाभ्यां विद्वद्वराभ्यां सहायेन मुद्रापितमस्ति। एतावत्पर्यन्तं तु काशिकायाः विषये समग्रं सम्पूर्णतया एतैः इदानीं मल्हर् कुलकर्णी महोदयैः स्पष्टीकृतमस्ति। महोदयेन सूचितं तत् सर्वमपि वयम् अनुपालयितुं प्रयत्नं कुर्मः। यदि अत्र विद्यमानाः इदानीं कुलकर्णी महोदयं यदि किमपि प्रश्नमिच्छन्ति, ज्ञातुमिच्छन्ति चेत् कृपया पृच्छन्तु इति प्रार्थये। केऽपि वर्तन्ते वा? यः कोऽपि प्रश्नः नो चेत् ज्ञातुमिच्छति व्याकरणस्य विषये यं कमपि अंशम् उद्दिश्य ज्ञातुमिच्छन्ति, न केवलं काशिकायाः संस्कृतपरिषदः काशिकायाः विषये साधारणतया व्याकरणशास्त्रस्य विषये यत्किमपि ज्ञातुमिच्छन्ति, एतादृशाः महानुभावाः इदानीम् अत्र प्राप्ताः वर्तन्ते अस्माकं कृते। वयं तु तत्र गत्वा
ज्ञातुं न प्रभवामः, प्रष्टुं न प्रभवामः। इदानीं साक्षात् अत्र वर्तन्ते, तस्मात् एकेचन प्रश्नाः वर्तन्ते चेत्, सन्देहाः वर्तन्ते चेत् पृच्छन्तु। अस्तु, तर्हि सुब्रह्मण्य अस्तु महोदय, अस्तु महोदय, समापयतु। महोदय धन्यवादाः। महता श्रमेण भवता साधितम् इदं सर्वं स्पष्टीभवति यत् महता श्रमेण साधितं सर्वं भवति। एवञ्च काशिकायाः पुनर्मुद्रणार्थं वयं चिन्तयन्तः स्मः, परन्तु उट्टङ्कणावसरे पुनः दोषाः आवर्तिताः भवेयुः इति काचित् भीतिः अपि अस्माकम् अस्ति। यतः भवता उक्तं तस्मिन् समये 1969 तमे वर्षे मुद्रितसमयः अत्यन्तं पुरातनः समयः विद्यमानव्यवस्थायां कृतं स्यात्। एवञ्च भवता उक्तम् इदानीं 7 तत्र पाण्डुलिपिग्रन्थाः परिशीलिताः, इदानीं 70 अधिकपाण्डुलिपिग्रन्थाः उपलभ्यन्ते इति। तेषां सर्वेषां तत्र समीकरणं करणीयम्। एवञ्च भवन्तः यदि अत्र विद्यमान तत्र मुद्रणदोषाः इति वक्तुं शक्यते, पाठभेदः वा भवतु, क्वचित् पाठभेदः अपि भवितुमर्हति, क्वचित् मुद्रणदोषः अपि भवितुमर्हति। यदि भवन्तः तां सूचीं यच्छन्ति, एवञ्च अन्य पाण्डुलिपिग्रन्थैः सह तुलनां कृत्वा यदि भविष्ये मुद्रणार्थं वयं प्रयत्नं कुर्मः तर्हि बहु सहायकं भवति इति अहं प्रार्थयामि। एवञ्च श्रमेण साधितं यत् प्रायः भवतां शोधका PhD कालात् आरभ्य भवन्तः श्रमं कुर्वन्तः सन्ति, तत् अत्र स्पष्टं भवति यत् भवतां श्रमः दृश्यते एव। एवञ्च अत्यन्तं वयम् उपकृताः महोदय, धन्यवादाः। उत्तमं सारगर्भितम् आसीत् भवतां भाषणम्। एवञ्च बहवः अत्र श्रोतारः विद्यन्ते, तेपि एतस्य लाभान्विताः अभवन् इति अहं चिन्तयामि। धन्यवादाः। पुनः श्वः एवञ्च परश्वः कार्यक्रमः न भविष्यति, शनि-रविवासरयोः कार्यक्रमः न भविष्यति। पुनः सोमवासरे नीलकन्दन् महोदयानां तत्र व्याख्यानं भविष्यति। सोमवासरे 15 दिनाङ्के। एवञ्च ध्वनि केरलराज्यात् आचार्य नीलकन्दन् महोदयानां व्याख्यानं भविष्यति। एवञ्च संस्कृतसाहित्ये ध्वनिप्रभावः इति, संस्कृतसाहित्ये ध्वनिप्रभावः इति विषयः। एवञ्च 11 वादने सोमवासरे पुनर्मिलामः। तावत्पर्यन्तं सर्वेभ्यः तदपि आचार्य पुल्लेल श्रीरामचन्द्रुडु महोदयानां स्मृति व्याख्यानमिति। एवञ्च वयं भवन्तः जानन्ति संस्कृत अकाडेम्याः निदेशकानां स्मृति व्याख्यानानि अपि अत्र चलन्तः सन्ति। तत्र तस्मिन् सन्दर्भे इदानीम् आचार्य पुल्लेल श्रीरामचन्द्रमहोदयानां स्मृति व्याख्यानं सोमवासरे भविष्यति। सोमवासरे यद् व्याख्यानं भविता तद् पुल्लेल श्रीरामचन्द्रमहोदयस्य स्मृतिव्याख्यानं, तत्र व्याख्याता भविष्यति श्रीमान् नीलकन्दन् महोदयः केरलराज्यात्। संस्कृतसाहित्ये ध्वनिप्रभावः इति तत्र विषयः। 11 वादने तत्र समयः भविष्यति। एवञ्च सर्वेभ्यः स्वागतं पुनः आमन्त्रयामि। तावत्पर्यन्तं धन्यवादाः। महोदय किञ्चित् अहं भवद्भिः सह अस्य प्रेजेण्टेशन् विषये वार्तां कर्तुम् इच्छामि। सर्वे जनाः गच्छन्तु। किं निमिषद्वयम् अहं वक्तुं शक्नोमि? आं महोदय। अधुना मीटिङ्ग् लीव् कुर्वन्तु सर्वे जनाः। अस्तु, पुनः आगच्छामः। कृपया पुनरागच्छामः, वयं सर्वे पुनरागच्छामः। निमिषद्वयमेव अपेक्षते। आं महोदय। ओम्।